सुप्रभातम्। मम नाम कृष्णार्चना। अद्यतनीय प्रार्थनाकालसभायाः कार्यक्रमाः अष्टमी बा कक्षायाः छात्रैः प्रस्तूयन्ते। भारतम् अस्माकं मातृभूमिः। भारतीया सर्वे अस्माकं भ्रातरः। इयं मातृभूमि प्राणेभ्योऽपि प्रियतर भवति। अस्या समृद्धो विविधसंस्कृतो च वयं सम्मानेव वयमस्याः सुयोग्य अधिकारिणो भवितुं सदा प्रयत्नाः भवेम। अस्माकं मातापितरौ गुरुश्च सम्मानेव सर्वे सह शिष्टता व्यवहारेम। वयं पशुपक्षिणां प्रति दयालु भविष्यामः। भारतं भारतीयां च विश्वासपात्रतां प्रतिज्ञानीम। तेषामेव कल्याणे समृद्धौ च अस्माकं सुखं निहितमस्ति। जयतु जयतु भारतम्। विद्यालये विश्राम। प्रतिज्ञा तीर्था द्वारा पाठिता। सुविचाराः सन्मार्गदर्शकाः भवन्ति।
तादृशमेकं सुविचारं स्वीकृत्य आगच्छति गौतम इन्द्रनील च। सुप्रभातम्। अद्यादिनसुविचारः जननी जन्मभूमिश्च स्वर्गत् अपि गरीयसी। अर्थः मदर एंड मदरलैंड ग्रेटर देन हेवन। सुविचार पुनरपि वदामि। जननी जन्मभूमिश्च स्वर्गत् अपि गरीयसी। धन्यवाद। लोके किं किं सम्भवति इति आगच्छतः अवलोकनाय आवणी कृष्णप्रिया च। सुप्रभातम्। अद्य दिनस्य मुख्यवार्ताः। प्रथमं तावत् राष्ट्रियवार्ताः। राष्ट्रपतिनिर्वाचने स्पर्धमानः विपक्षसङ्घस्य तानाजी यशवंत सिन्हा सोमवारस्य नामाङ्कनपत्रिका कार्यदर्शी पी.सी. मोदी एवं मुख्य वारणाधिकारी द्रौपदः नाम राज्ये भाजपादलस्य आधिपत्यं सर्वं यस्य। अन्ताराष्ट्रियवार्ताः। भारतम् अफगानिस्तानाय 3 मेट्रिक टन मीट् गोधूमर्चनम् अफगानिस्तानाय प्रेषयति। श्रीलंका प्रधानमन्त्री निजसाहसदाना सूचितवान् यत् सः आर्थिकस्थितिः सुदृढितं ऋणं ग्रहीष्यति। बांग्लादेशस्य दृढतां सेतुः उद्घाटितः। अपि च कायिकवार्ताः। द्वितीयः अन्तिमविंशतिः क्रिकेट् सन्दर्शः अद्य भारत-इङ्ग्लेण्ड् देशयोः मध्ये डबलिन् नगरे क्रीडिष्यते। टोकियो ओलम्पिक् पत् विजेता दीपक पुनिया अन्तः 23-वर्षीयाणां द्वन्द्वसङ्घर्षे किर्गिस्तानस्य बिश्केक्-नगरे कांस्यपदकं विजितवान्। भारतीयकालानुसारं सङ्घर्षः रात्रौ 9 समारभ्यते। प्रथमे सङ्घर्षे शनिवासरे 7 क्रीडकानाम् अवशिष्टौ भारतेन सङ्घर्षः विजितः। जुलै मासस्य प्रथमदिनाङ्कतः भारतस्य इङ्ग्लण्ड् देशीययात्रा समारभ्यते। इति वार्ताः। धन्यवादाः। शुभदिनम्। विशेषकार्यक्रमस्य अभावे अस्माकं प्रातःकालीनसभा अपूर्णा भवति। अतः अत्र आगच्छति निवेद्। केचनं श्लोकम् आलापितुम् इच्छामि। भवन्तः श्रूयन्तु। उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः। न हि सुप्तस्य सिंहस्य प्रविश्यन्ति मुखे मृगः। पुस्तके पठतु पाठा जीवनेनैव साधितः। न हि किं भवेत्तेन पाठेन जीवने यो न साधकः। प्रियवाक्यप्रदानेन सर्वं तुष्यन्ति मानवः। तस्मात् प्रियं न वक्तव्यं वदने का दरिद्रता। आशयसंवेदनोपाधिः भवति। अत्र संस्कृतभाषायाम् एकं सम्भाषणं स्वीकृत्य आगच्छतः अमोघा नम्रता च। विद्यालय सावधान, विश्राम सावधान। सुप्रभातम्। भवत्याः नाम किं? What is your name? मम नाम अमोघा। My name is अमोघा। भवती कस्यां कक्षायां पठति? Which class do you study in? अहम् 8मी कक्षायां पठामि। I am studying in class 8. भवत्याः विद्यालयस्य नाम किं? What is the name of your school? मम विद्यालयस्य नाम केन्द्रीयविद्यालय केट्रोनगरं भवति। The name of my school is केन्द्रीयविद्यालय केट्रोनगरम्। भवती कुत्र निवसति? Where do you live? अहं बक्कडं ग्रामे निवसामि। I live in बक्कडं। भवतः दिनं शुभं भूयात्। Have a nice day. धन्यवादाः। शुभदिनम्।
भवत्याः नाम किं? What is your name? मम नाम अमोघा. My name is Amogha. भवती कस्यां कक्षायां पठति? Which class do you study in? अहम् 8वी कक्षायां पठामि. I am studying in class 8. भवत्याः विद्यालयस्य नाम किं? What is the name of your school? मम विद्यालयस्य नाम केन्द्रीय विद्यालय केल्ट्रोन् नगरं भवति. The name of my school is केन्द्रीय विद्यालय केल्ट्रोन् नगरम्. भवती कुत्र निवसति? Where do you live? अहं बकलं ग्रामे निवसामि. I live in Bakalam. भवतः दिनं शुभं भूयात्. Have a nice day. धन्यवादः. शुभदिनम्. विद्यालय सावधान विश्राम. सावधान विश्राम. अद्य अस्माकं विद्यालयस्य केचन छात्राः तेषां जन्मदिनम् आचरन्ति. वयं सर्वे मिलित्वा जन्मदिन आशंसा करिष्यामः. अहं प्राचार्यमहोदयान् प्रति निवेदयामि यत् जन्मदिन आशंसापत्रं प्रदाय छात्रान् अनुगृह्णन्तु. Good morning, my name is Preeti. I am studying class 4th. My ambition to become a teacher. Good morning, my name is Priya. I am studying class 4th. My ambition is to become an engineer. Good morning, my name is Devendra. I am studying 6th. My ambition is to become a football player. अस्माकम् अद्यदिनस्य प्रातःकालीनसभा कार्यक्रमाः रोचन्ते इति विश्वासः. धन्यवादाः. शुभदिनम्. Good morning, children. Good morning. So today's morning assembly was presented by students of class 8B. So the special item they did was good. So it helped us all to understand the common sentences that we use in our everyday speech, how it is used in Sanskrit. So now there is another announcement from sports department. 2 wristwatches, 1 water bottle and an umbrella have been found from the school premises. Those students who have lost it are requested to meet Arshana madam and collect the same. Thank you. I forgot one thing. The scouts clap for class students of 8B. Good morning, children. So once again it's a reminder regarding when you should clap. Okay? Please don't clap unless and until the teacher makes an announcement to give a scout clap. Okay? We know that they are all doing well, but we will give them a clap together at the end of the program. In between, you need not clap. Now here's another announcement regarding your CCT, that is Critical and Creative Thinking Test, Battery 2. Okay? One we had already written in the month of April, now we are going to have for the month of June. The test is conducted tomorrow. It is in the online platform itself for classes 3 to 12. For children of classes 3, 4, 5, the link will be active from 8 a.m. tomorrow till 8 a.m. on 1 July. Okay, so you have enough time
And for all the classes, the link from 6 to 12, the link will be active from 5:30 to 8 p.m. tomorrow. The link will be shared in the respective WhatsApp group by the class teacher, and it is mandatory for everyone to write because these marks will be taken towards your internal assessment. So please confirm that you finish it and submit in time, and all the students should note down the marks. Okay, it is auto checked, immediately you can see the marks, so please note down the marks in your notebook also. So have a good day, children. Thank you.